ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं हिरण्यवर्णां हरिणीं सुवर्णरहितस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। श्रीं सौः दुं ओं नमो भगवती हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणी मम हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं ताम् आवह जातवेदो लक्ष्मीमल्पगामिनीं यस्यां हिरण्यं विन्देयङ्गामस्वं पुरुषानहं। श्रीं सौः दुं ओं नमो भगवती हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणी हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं अश्वपूर्वामृतमध्यं हस्त्यनादप्रबोधिनीं श्रीं देवीमुपह्वये श्रीर्मादेवी जुष्टां। श्रीं सौः दुं ओं नमो भगवती हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणी हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय मम दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं कंसोऽस्मितां हिरण्यप्राकारां मार्द्वाञ्ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं। श्रीं सौः दुं ओं नमो भगवती हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणी हिरण्यं समृद्धिं देहि मे स्वाहा। ऐं ह्रीं श्रीं ऐं श्रीं आपदुद्धरणाय ह्रां ह्रीं ह्रूं अजामलबद्धाय लोकेश्वराय स्वर्णाकृष्णभैरवाय दारिद्र्यविद्वेषणाय महाभैरवाय नमः। श्रीं ह्रीं ऐं चन्द्रां प्रभासां यस्ताज्वलन्तीं श्रीं लोके देवदुष्टा मुदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीर्मेनस्य तां त्वां वृणे। श्रीं सौः दुं ओं नमो भगवती हिरण्ये हिरण्योद्भवे हिरण्येश्वरी हिरण्यवर्षिणी हिरण्यं समृद्धिं देहि मे स्वाहा।